ततो धुतसटः कोपात् कृत्वानादं सुभैरवम् पपातासुरसेनायां सिंहो देव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघानसमहासुरान् चित्पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि पृथक् विच्छिन्नबाहुशिरस कृतास्तेन तथा परे पपौचरुधिरङ्कोष्ठादन्येषान् धुतकेसरः क्षणेन तद्बलम् सर्वम् क्षयन्नितम् महात्मन तेन केसरिणा देव्या वाहनेनातिकोऽपि न श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् च क्षयितम् देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिता धरः आज्ञापयामासचतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छद गत्वा च सासमानीयताल्लघु येषेष्वाकृष्य बद्ध्वा वाम् यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये धूम्रलोचनवधो नाम षष्ठोऽध्यायः